रुचिं भजन्ते ये सन्तः कचिचिदरुणामेव भवति विरञ्चे प्रेयस्य तरुणतर शृङ्गारलहरी गभीराभिर्वाग्भिः विदधति सदा रञ्जनमणि सवित्रीभिर्वाचां शशिमणिशिलाभङ्गरुचिभिः वशिन्याद्याभिस्वां सहजननि सञ्चिन्तयति यः सकर्ता काव्यानां भवति महतां भङ्गिरुचिभिः वचोभिर्वाग्देवी वदनकमला मोदमधुरैः तनुच्छायाभिस्ते तरुणतरणि श्रीसरणिभिः दिवं सर्वामुर्वीं अरुणिमणिमग्नां स्मरति यः भगवतस्य तस्य गणनयनशालीननयना सहोर्वश्यावश्य कलिकलिनगीर्वाणगणिका मुखं बिन्दुं कृत्वा कुजयुगमदस्य तदतो आराधं ध्यायेभ्यो परमविशिते मन्मथकलां ससज्ज संक्षोभं नयति वनिता इत्यतिलघु त्रिलोकीमप्याशु भ्रमयति रविदुस्तनयुगां किरन्ति मङ्गेभ्यः किरणनिगुरुं पामुदरसं रुदित्वा मादत्ते श्रीमकरशिलामूर्तिमिव यः सर्वाणां गर्भं शमयति शकुन्तादिपैव जरभ्युष्टान् दृश्य सुभयति सुधाधारशिरया अटिलेका तन्वीं तवन शशिवैश्वानरमयी निषण्णां षण्णामा युगलिनमलानां तव कलां महापद्माटव्यां हृदिकमलमायेन मनसा महान्तं पश्यन्तो ददति परमानादलहरी भवानी त्वं दासे मयि वितर दृष्टिं सकरुणा इति स्तोतुं वाञ्छन् कथयति भवानी त्वमिति यः तदैव त्वं तस्मै दिशसि निज सायुज्य पदवीं मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदां त्वया कृत्वा